नमस्कार बंधू भगिनींनो, धार्मिक अध्यापन या माझ्या यूट्यूब चॅनलमध्ये तुम्हा सर्वांचे स्वागत आहे. मी आज तुम्हाला श्रीमद परमहंस श्री वासुदेवानंद सरस्वती टेंबे स्वामी महाराज यांनी लिहिलेले घोरोत्कष्टोद्धरण स्तोत्र स्पष्ट उच्चारात म्हणून दाखवणार आहे. मनुष्याला काही ना काहीतरी समस्या या असतातच. कुणाला शनीची साडेसाती असते तर कुणाला राहू केतू दोष असतात, दुष्ट नजरबाधा असते आणि यातून सुटका होण्यासाठी आपला गुरु प्रबळ करावा लागतो. यासाठी आपण गुरु महाराजांची काही ना काहीतरी सेवा करावी. तुम्ही जसे नित्य पूजेमध्ये रोजची प्रार्थना म्हणता, स्तोत्र म्हणता, त्याचबरोबर जर हे घोरोत्कष्टोद्धरण स्तोत्र म्हटले म्हणजे तुमच्या आयुष्यात कोणत्याही प्रकारचे कष्ट आले तरी त्यापासून तुमची सुटका होते. हे स्तोत्र जर तुम्हाला म्हणायला जमत नसेल तर सुरुवातीला तुम्ही ऐका आणि त्यानंतर तुम्ही ते दररोज वाचा. आपण हे स्तोत्र संकल्पपूर्वक करायचे असेल तर उद्यापासून 21 दिवसांची गुरुसेवा सुरू होते, म्हणजेच 27 तारखेपर्यंत, दत्त जयंतीपर्यंत ती पूर्ण होईल. कमीत कमी रोज 11 वेळा तरी वाचावे. न जमल्यास ऐका, म्हणजे तुमचे कष्ट हळूहळू कमी होतील आणि आनंदी जीवन जगाल. श्री स्वामी समर्थ. अथ घोरकष्टोद्धरणस्तोत्रं प्रारंभ. श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव. भावग्राह्य क्लेशहारी स्नुकीर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. त्वं नो माता त्वं पिता तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशे त्वहराशु त्वदन्यं त्रातारं नो वीक्षैश्चास्तजूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. नान्यस्त्राता नापि दाता न भर्ता तत्तो देवं त्वं शरण्योऽकहर्ता. कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान् नमस्ते. धर्मे प्रीति सन्मत्ति देवभक्ति सत्सङ्गाप्ति देहि मुक्तिं च भुक्तिं भावासक्ति चखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्. श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव. भावग्राह्य क्लेशहारी स्नुकीर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. त्वं नो माता त्वं पिता तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशे त्वं हराशु त्वदन्यं त्रातारं नो वीक्षैषास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता तत्तो देवं त्वं शरण्योऽकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीति सन्मति देवभक्ति सत्सङ्गाप्ति देहि मुक्तिं च भुक्तिं भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहरिस्नुकर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशे त्वहराशु त्वदन्यं त्रातारं नो वीक्षैषास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता तत्त्वो देवं त्वं शरण्योऽकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीति सन्मति देवभक्ति सत्सङ्गाप्ति देहि मुक्तिं च भुक्तिं भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभतं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहरिस्नुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशे त्वहराशु त्वदन्यं त्रातारं नो वीक्षैषास्तजूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवं त्वं शरण्योऽकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीति सन्मत्ति देव भक्ति सत्सङ्गाप्ति देहि मुक्तिं च भुक्तिं भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव। भावग्राह्य क्लेशहरिस्नुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशे त्वहराशु त्वदन्यं त्रातारं नो वीक्षैषास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता तत्त्वो देवं त्वं शरण्योऽकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीति सन्मत्ति देव भक्ति सत्सङ्गाप्ति देहि मुक्तिं च भुक्तिं भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहरिस्नुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशे त्वहराशु त्वदन्यं त्रातारं नो वीक्षैषास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता तत्तो देवं त्वं शरण्योऽकहर्ता। पूर्वात्रेयानुग्रह पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीति सन्मति देव भक्ति सत्संगाप्ति देहि मुक्तिं च भुक्तिं। भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहरिस्नुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशे त्वहराशु त्वदन्यं। त्रातारं नो वीक्षैषास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवं त्वं शरण्योऽकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीति सन्मति देव भक्ति सत्संगाप्ति देहि मुक्तिं च भुक्तिं। भावासक्ति चखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव। भावग्राह्य क्लेशहरिस्नुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशे त्वहराशु त्वदन्यं। त्रातारं नो वीक्षैषास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवं त्वं शरण्योऽकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीति सन्मति देव भक्ति सत्सङ्गाप्ति देहि मुक्तिं च भुक्तिं भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। इति श्री वासुदेवानंद सरस्वती स्वामी विरचित गोरकष्टोद्धरण स्तोत्र संपूर्णम्।